श्रीमद्भागवतं पञ्चमस्कन्धः अद एकविंशोऽध्यायः। श्रीसुकोवाच एतावानेव भूबलयस्य संनिवेश प्रमाणलक्षणतो व्याख्यातः एतेन हि दिवो मण्डलमानं तत्विद उपदिशन्ति यदा द्वितलयो निष्पावादीनां ते अन्तरेण अन्तरिक्षं तदुभयसन्तितं यन्मध्यकतो बहवां स्तबधाम्बदिस्तबन आदपेन त्रिलोकिं प्रदपदि अवभाषयति आत्मभाषा स एष उदकयन दक्षिणायन वैशुवत संज्ञाभिः मान्य शैक्रिय समानाभिः गतिभिरा रोकन अवरोकन समान स्थानेषु यदा सवनम् अभिपद्यमानो मकरादिशो राशिष्व होराद्राणि दीर्घस्रव समानानि विदत्ते यदा मेष तुलयोर्वर्तते तदा होराद्राणि समानानि भवन्ति यदा वृषभादिषु पञ्चषु च राशिषु सरति तथा हान्येव वर्धन्ते ह्रसति च मासे मास्येकैका कटिकाराद्रिषु यदा वृश्चिकादिषु पञ्चषु वर्तते तथा होराद्राणि विपर्ययानि भवन्ति यावत् दक्षिणायन महानि वर्धन्ते यावत् उदकयनं राद्रयः एवं नवकोटय एक पञ्चाशल्लक्षाणि योजनानां मानस उद्दर पर्वतनस्य उपदिशन्ते तस्मिन्नैन्द्रिये पूर्वः मान्मेरोः देवतानीं नाम दक्षिणतो यां संयमनीं नाम पश्चात् वारुणीं निम्लोचनीं नाम उद्धरत सौम्यां विभावरीं नाम दाशुदय मध्याह्नास्तमय निशीदानि ते भूतानां प्रवृत्ते निवृत्ते निमित्तानि समय विशेषेण मेरो चतुर्दिशम् तत्रत्यानां दिवशमध्यङ्गत एव सता आदित्यस्तपति सव्येनाचलं दक्षिणेन करोति यत्रोदेति तस्यः समान शूत्रनिवाते निम्लोचते यत्र क्वचन सन्ध्येनापि तपति तश्च हैष समान शूत्रनिवाते प्रस्वावयति तत्र कथं न पश्यन्ति एतं समनुपश्येरण् यदा सैन्द्रिया बुद्ध्या प्रचलते पञ्चदश कटिकाभिर्यां यां सभाद कोटिद्वयं योजनानां शातत्वा दशलक्षाणि साधिकानि चोभयाति एवं ततो वारुणीं सौम्यामैन्द्रीं च पुनस्ततान्ये च ग्रहा सोमादयो नक्षत्रैः सख ज्योतिश्चक्रे समभ्युद्यन्ति सख वा निम्लोचन्ति।